श्रीगुरुचरणकमलेभ्यो नमः। श्रीपरमात्मने नमः। अर्जुनोवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागश्च ऋषिकेश पृथक् केशिनिषूदनः। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्याज्यं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः चिज्ञिदाथवा कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमः त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदातपा कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतन्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चयं मतमुत्तमम् एतत्तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागस्तामसः परिकीर्तितः दुःखमित्यपि यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यव्यप्त्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव त्यागः सात्विको मतः न द्वेष्टा कुशलं कर्म कुशलेन सज्जते त्यागी तत्समाविष्टो मेधावी छिन्न संशयः न हि देवतां शक्यं त्यक्तुं कर्माणि शेषतः यस्तु कर्म फलात्यागी सा त्यागीत्यभिधीयते अनिष्टविष्टं मिश्रं च त्रिविधं कर्मणा फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पश्चैतानि महाबाहो कारणानि निबोध मे सांख्यं कृतान्ते प्रोक्तानि सिद्ध्ये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चीते तस्य हेतवः तत्रैवं पश्यति कर्तारमात्मानं केवलं तु यः पश्यत्यकृतविद्युत्वान् न स न पश्यति सतुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिरस्य निर्लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं प्रज्ञाता त्रिविधं कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिविधैव गुणभेदतः प्रोच्यते गुणसंख्यानि यथा वक्ष्णोतान्यपि सर्वभूतेषु येनैकं भावमव्यमीक्षते अविभक्तं च अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन ज्ञानं नानाभावान् पृथग्विधान् वेत्सर्वेषु भूतेषु तज्ज्ञानं विद्धि रायसम् यत्तु कृष्णवदित्येक कस्मिन् कार्ये सः यत्तु कृष्णवदित्येक कस्मिन् कार्ये सक्तः महेतुकम् अदात्वार्थवदल्पं च तत्तामसमुदाहृतम् एतं सङ्ग्रहीतामगद्वेषता कृतम् अफलापेप्सुना कर्म सत् यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजा समुदाहृतम् अनुबद्धं क्षयं कृष्णहिंसा मनवेक्षित पौरुषं मोहदारभ्यते कर्म यत्तत् तामसमुच्यते मुक्संगो न हंवादी धृत्युत्साह समन्वितः सिद्धिसिद्ध्यो निर्विकार कर्ता सात्विकोच्यते रागी कर्म फलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्षोकान्वितः कर्ता रासा परिकीर्तितः युक्त प्रकृत स्तब्ध सठो नैष्कृतकोलशः विषादी दीर्घहूति च कर्ता तामसोच्यते बुद्धिभेदं धृतिश्चैव गुणस्त्रिविधं शृणु बुद्धिभेदं धृतश्चैव गुणतस्त्रिविधं शृणु प्रोच्यते माशेषेण पृथक्त्वेन धनञ्जया प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं या वेत्ति बुद्धि सा पार्थ सात्विकी या धर्मधर्मं च कार्यं चाकार्यमेव मेव च अयथावत् जानाति बुद्धि सा पार्थ रायसी अधर्मं धर्ममिति या मन्यते तमसावृताः सर्वार्थान् विपरीताश्च बुद्धि सा पार्थ तामसी तत्यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारेण धृति सा पार्थ सात्विकी या धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थ रायसी या स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चुर्मेधा धृति सा पार्थ तामसी सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निकक्षति यत्तदग्रे विषमिव परिणामे व्यतोपमम्
ततसुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजं विषेन्द्रियसंयोगात् तद्यत्तदगरे प्रतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसः समुदाहृतम् न तदस्ति पृथिव्यां वा देवी देवीषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेवी शास्त्रेभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावैः प्रभवैः गुणैः तमोदम तपस्तौचं शान्तिराजमेव च ज्ञानविज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतेदाख्यं युद्धे चापि पलायनं दानमीश्वरभावश्च छात्रकर्म स्वभावजं कृषिगोरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यवरता सिद्धिं लभते नरः स्वकर्मनिरतासिद्धिं यथा विन्दते तत्क्षणु यथा प्रवृत्तिर्भूतानां येन सर्वविदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दते मानवः श्रेयान् स्वधर्मो विगुणा परधर्मात्मनिष्ठितात् स्वभावनियतं कर्म कुर्वान्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि त्यजेत् सर्वारम्भे दोषेण धूमेनाग्निर्वारताः असक्ता विद्य सर्वत्र जितात्मा विगतप्रियः निष्कर्म्यं सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथा प्रोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्या परा विद्याविस्तृया युक्तो धत्यात्मानं नियम्य च शब्दानि विषयांस्त्यक्त्वा रागद्वेषो वियुतस्य च वियुक्तसेवी लब्ध्वासि यत् वाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपासतः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्वासान्तो ब्रह्म भूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्वासान्तो ब्रह्म भूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मां विजानाति यावन्निश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्बाणो मद्व्यपाश्रयः मत्प्रसादात् वाप्नोति शाश्वतं पदमप्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगात्मुपाश्रित्य मच्चित्तः सत्तं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अचेदहंकारा न शोचति विदङ्क्षति यदहंकारमाश्रित्य न शोचेति मन्यसे मिथ्यै स व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुनेक्षसि यन्मोहात् कर्ष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृदये तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तव तदा तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इत्ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमश्चेतत् शेषेण यथेच्छति तथा कुरु सर्वगुह्यतमं भूयात् शृणु मे परमं वचा इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे व्यस्य सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा च ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषे वाच्यं न च मां योऽभ्यसूयति या इमं परमं गुह्य मद्भक्ते स्वविधास्यति भक्तिं मयि परां कृत्वा मामेवैष्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मान् धन्यः प्रियतरो भुवि अध्यस्येते या इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहमिष्टः स्यामिति मे मतिः श्रद्धावान् सूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः स्वान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कस्मिद्वेदच्छतं पार्थ त्वयि काग्रेण चेतसा कश्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जयः अर्जुनोवाच
नष्टो मोहः निर्लब्धा तत्प्रसादान् मयाच्युतः स्थितोऽधिगतसन्देहः करिष्ये वचनं तव। संजय उवाच इत्यं वासुदेवस्य पार्थस्य च महात्मनः संवादमस्तौ स मद्भुतं रोमहर्षणं व्यासप्रासाच्युतवाने तद्गुह्यमहं परं योगं योगेश्वराकृष्णात् साक्षात् कथयता स्वयं। राजन् संस्मृत्य संवादमद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः। तच्च संस्मृत्य रूपमत्यद्भुतं हरेः प्रसयो मे महाराजन् हृष्यामि च पुनः पुनः। यत् योगेश्वरः कृष्णो यत् पार्थो धनुर्धरः तत्श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशों तत्सत्। श्रीकृष्णार्पणमस्तु। यह गीता मैं श्री गुरुदेव के चरणों में समर्पित करता हूँ। उन्हीं की कृपा से मुझे प्राप्त हुई है। जय राम जी की।